अथ दिव्याः कवचम्। ॐ अस्य श्रीचण्डी कवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्म उवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तानेतानि नामानि ब्रह्माणैव महात्मना। अग्निना देहमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिद् शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना इन्द्रिगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा दिव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शारङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी। त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्री आग्नेयामग्निदेवता दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी उदिच्यां पातु कौमारी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेद् धस्ताद् वैष्णवी तथा। एवं दश दिशो रक्षे चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः। अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामिद्योत्तिनी रक्षेद् उमामूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवौ यरक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवरुमध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्योर्यो द्वारवासिनी कपोलौ कालिका रक्षेत्
कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका, अधरे च अमृतकला जिह्वां च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका, घण्टिकां चित्रघण्टा च महामाया च तालुके। कामाक्षी चिबुकं रक्षेद् वाचं मे सर्वमङ्गला, ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिकां नलकूवरी, स्कन्धयोः खड्गनी रक्षेद् बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेद् अम्बिका चाङ्गुलीषु च, नखाञ्छूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी। अस्तनौ रक्षेन्महादेवी मनः शोकविनाशिनी, हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेद् गुह्यं गुह्येश्वरी तथा, पूतना कामिका मृढं गुदे महिषवाहिनी। कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी, जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी, पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी। नखान् दृष्टा कराली च केशाश्चैवोर्ध्वकेशिनी, रोमकूपेषु कौबेरी त्वचं बागेश्वरी तथा। रक्तबज्जावसामासान्य स्थिमेदांशि पार्वती, अन्त्राळिकालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा, ज्वालामुखी नखज्वालां भेद्या सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा, अहङ्कारं मनोबुद्धिं रक्षेर्मे धर्मधारिणी। प्राणापानौ तथा व्यानम् उदानं च समानकं, वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी, सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा। आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी, यशः कीर्तिं च लक्ष्मीं च धनं विद्रां च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके, पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी। पन्थानं सुपथां रक्षेन् मार्गं क्षेमकरीस्तथा, राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता। रक्षाहीनं तु यतस्थानं वर्जितं कवचेन तु, तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पद्मेकं न गच्छेतु यदीच्छेच्छूद्भमात्मनः, कवचेनावृत्तो नित्यं यत्र यत्रैव गच्छति। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः, यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्। परम् ऐश्वर्यमतुलं प्राप्स्यते भूतले पुमान्, निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृत्तः पुमान्, इदं तु दिव्याः कवचं देवानामपि दुर्लभम्। यः पठेत प्रयतो नित्यं त्रिसन्ध्यं प्रश्रद्धान्वितः, दैवी कला भवेत् तस्य त्रैलोक्यस्वपराजितः। जीवेद् वर्षशतं साग्रमप मृत्युविवर्जितः, नश्यन्ति व्याधयः सर्वे लूताभिस्फोटकादयः। स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्, अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः, सहजा कुलजा माला डाकिनी शाकिनी तथा।
अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाक्ष यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते मान्योन्नतिर्भवेद्रागस्तेजो वृद्धिकरं परं यशसा वर्धतेषु अपि कीर्तिमण्डितभूतले जपेत सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते शैले वनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत् सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ओम श्रीदिव्याः कवचं श्रीदुर्गार्पणमस्तु। ओम दुर्गादिव्यै नमो नमः। अथ कीलकं विनियोग। ओम अस्य श्री कीलक मंत्रस्य शिव ऋषिः अनुष्टुप छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठांगत्वेन जपे विनियोगः। ओम नमश्चंडिकायै। मार्कंडेय उवाच। ओ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेमं वाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्यच्युट्टनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धेत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस्य तां यथावनियन्त्रणां सोऽपि क्षेमं वाप्नोति सर्वमेवं न संशयः कृष्णायां व चतुर्दश्याम् अष्टाम्यां व समाहितः ददाति प्रतिगृह्णाति नानथेषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्किलां विधायैनां नित्यं जपति संस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यतस्तस्य भयं क्वापीह जायते नापमृत्युवशं याति मृत्यो मोक्षं वाप्नुयात् आत्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधे सौभाग्यादि च यत्किञ्चिद् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्य आरोग्य संपदः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनः। ओम इति दिव्याकीलक स्तोत्रम् श्रीदुर्गार्पणमस्तु। अथ अर्गला स्तोत्रम् विनियोग। ओम अस्य श्री अर्गला स्तोत्रमन्तस्य विष्णुर्ऋषिः अनुष्टुपछन्दः श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठांगत्वेन जपे विनियोगः। ओम नमश्चंडिकायै। मार्कंडेय उवाच।
ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभविद्रा विविधात्रिवरदे नमः। रूपं देहि जयं देहि यशो देहि दुशो जहि महिषासुरनिर्णाशि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दुशो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि दुशो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपं देहि जयं देहि यशो देहि दुशो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दुशो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि दुशो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि दुशो जहि त्वदभ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि दुशो जहि चण्डिके सततं ये त्वा मर्चन्तीह भक्तितः। रूपं देहि जयं देहि यशो देहि दुशो जहि देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि दुशो जहि विदेहि दुष्टानाशं विदेहि बलमुच्चकैः। रूपं देहि जयं देहि यशो देहि दुशो जहि विदेहि देवि कल्याणं विदेहि परमां श्रियं। रूपं देहि जयं देहि यशो देहि दुशो जहि सुरासुरशिरोरत्न निघृष्टचर्यम्बिके। रूपं देहि जयं देहि यशो देहि दुशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि दुशो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि दुशो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दुशो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि दुशो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दुशो जहि इन्द्रियाणि पतिसद्भाव पूजिते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दुशो जहि देवी प्रचण्डदौर्दण्ड दैत्यदर्पविनाशिनी। रूपं देहि जयं देहि यशो देहि दुशो जहि देवी भक्तजनोद्याम दत्तानन्द्योदयम्बिके। रूपं देहि जयं देहि यशो देहि दुशो जहि पत्नीन्मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वर्वाप्नोति सम्पदाम्। ॐ इति दिव्या अर्गला स्तोत्रम् श्रीदुर्गार्पणमस्तु।